ओम श्री गुरुभ्यो नमः हरिः ओम आगमार्थं तु देवानांगमनार्थं तु रक्षतां कुरु घण्टारवन्नित्यं देवताह्वानलाञ्छनम् एष रक्षोहर श्रीमान् सर्वासुरविनाशनः अनेन घण्टामभ्यर्थवादयेत्तामनोहरं देहो देवालयः प्रोक्तो जीवो देवस्माशवः यजेर्ज्ञानमार्गं सोऽहं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलं शुद्धस्फाटिकवित्तिका विलसते स्तम्भैश्च हैमेषुभैः द्वारैश्चामररत्तराज खचिते शोभावहे मण्डिलेः तत्रान्यैरपि चित्रशङ्खसबलैः प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्टपयुते विचितैश्च सोपानकैः नानारत्नविनिर्मितैश्च कलशैरत्यन्धरोभापकं माणिक्योज्ज्वलदीपदे विरचते लक्ष्मीविलासात्मनं ध्यायेर्मण्डपवर्तनेषु कलशैः एवं सारकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये ॐ पूर्वद्वारे द्वारश्रीर्मः धात्रेर्मः विधात्रेर्मः दक्षिणद्वारे द्वारश्रीर्मः चन्दार्मः प्रचण्डार्मः पश्चिमद्वारे द्वारश्रीर्मः ध्वजाजर्मः उत्तरद्वारे द्वारश्रीर्मः शङ्खनिधजैर्मः पुष्पनिधजैर्मः द्वारपालकपूजां समर्पयामि ओं ह्रीं परमात्माद्यशेषगुरुवार्म्यक्रमेण स्वगुरुपादां पुण्यं यावत्तावत् प्रणौमि आसमन्द्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कुर्वोदेवता आधारशक्तिकमलासनाय नमः पृथ्वीत्वया धृतालोका देवित्वमुष्टुना ददा पञ्चधारयवान् देवी पवित्रं गुरुशासनं कूर्मासनाय नमः अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्ते निषन्तुषवाद्र ईक्ष्णदमश्रमः आकाजा कल्पान्तदहनोपमा भैरवायनमस्तुभ्यमनुज्ञां धातुमर्हसि अपक्रामन्तो भूताद्या सर्वे ते भूमिभारकाः सर्वेषामविरोधेन ब्रह्मकं वसमारभे ॐ क्षं ब्रं लं यं अस्त्राय भट ॐ गुरुभ्यो नमः गङ्गणप्रजैर्मः दुर्गाजीर्मः क्षं क्षेत्रमालार्मसं सरस्वतीर्मः पं परमात्मैर्मः प्रणवस्य परब्रह्म ऋषिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः ओं भूः ओं भुवः ओं स्वहं ओं सत्यम् ओमावो ज्योतिरहों ब्रह्मभूर्भुवस्वरों ओं नमो नारायणाय गंगाद्या सर्वतीर्थ सन्निहिता सन्तोषी गंगे श्री भागीरथी तच्छिञ्जोरावृणी भय गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्मः ब्रह्मानुषेभ्यः ऊर्ध्वञ्जिगातु भयशतं शन्नोऽस्तु द्विपदे एषं चतुष्पदे ओं शान्तिः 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 आत्मशरीरशुद्धिरस्तु कलशार्चनं करिष्ये कलशस्य मुखे विष्णुकण्ठे रुद्रसमाहिताः पुने तत्र स्थितो ब्रह्माब्धे मातृगणास्ताः कुक्षौ तु सागराः सर्वे सप्तद्वीपावसुन्दराः ऋग्वेदोऽथ यजुर्वेदः ह्यद्रवणः अङ्गैस्तुशिरा सर्वे कथं समाहिताः अत्र गायत्री सावित्री शान्तिपुष्टिकरी तथा आजान्तु मम देहस्य दुर्दक्षयकारकाः सर्वे समुद्राश्रितस्तीर्थानि जलधारदाः गङ्गे जयमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सन्निधिं कुरु कलशदेवताभ्यो नमः ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तरे स्वदक्षिणदिग्भागे भूमौ चतुरस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य प्रक्षालितमाधानं शङ्खन्निधाय ॐ ॐ ॐ इति प्रणवेन जलमापूर्य शङ्खाय नमः चक्राय नमः क्षं नरषी भव क्षममृती भव शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्यायुध्महे पद्मगर्भाय देवीः तन्नशङ्खप्रचोदयात् पाञ्चजन्यायुध्महे पद्मगर्भाय देवीः तन्नशङ्खप्रचोदयात् पाञ्चजन्यायुध्महे पद्मगर्भाय देवीः तन्नशङ्खप्रचोदयात् त्रैलोक्यां जानतीर्थानि वासुदेवस्याज्ञाशङ्खे तिष्ठन्राजेन्द्र तस्मात् शङ्खं प्रपूजयेत् त्वं पुरासागरोत्पन्नो विष्णुना विदितक्रे गर्भा देवानिनारीणां विशीर्यन्ते सहस्रदातवनाथेन पाताले पाञ्चजन्यनमोऽस्तुते विलयञ्जान्ति पापानि हिमवद्भास्करो देवशङ्कस्य किं पुनस्परशनेन तोत्वा शङ्खं करे कृत्वा मन्त्रे रेतुपरैवत वैष्णवे स्नापित गोविन्दं तस्य पुण्यमनन्तकं शङ्खतीर्थं कलशोत्कैर्यं निक्षिप्य देवस्य मूर्तिस्त्रि प्रोक्ष्य पूजो ग्रणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्य दन्तोजं भ्रापितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत् आत्मने नमः अन्तरात्मने परमात्मने नमः गन्धपुष्पाक्षतधूपदीपनैवेद्यनमस्कारादि सर्वोपचारपूजा समर्पयामि भोदीपदेवरूपस्त्वं क्रमसाक्षिः विग्रहकृत यावत् क्रमसमाप्तिः स्यात् तावत् त्वं सुस्थिरो भव दीपाधारयन्त्राय नमः महालक्ष्मी नमः षोडशोपचारपूजा समर्पयामि ॐ करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणपतिप्रसादसिद्ध्यर्थं महागणपतिपूजां करिष्ये ॐ हस्ते दूर्वाक्षरान् गृहीत्वा गणपतिं ध्यायेत् ॐ गणानां त्वा गणपतिं भवामहे कविं कवीनां उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदा आनशृण्वन्नोतिवसीदसादरम् ॐ भूर्भुवस्वरों श्रीमन्महागणाधीश्वरम् आवाहयामि आवाहितमहागणाधीश्वराय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि वाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि उपवीतं समर्पयामि आवरणं समर्पयामि गन्धपुष्पाक्षतां समर्पयामि नवपूजां करिष्ये
ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः फालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेजस्रवदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि वनस्पतिरसोत्पन्नो गन्धाढ्यो धूप उत्तमः आघ्रेजस्रवदेवानां धूपोऽयं प्रतिगृह्यताम् धूपमाघ्रापयामि साध्यन्द्रवत्तयुक्तमन्दिना ज्योतिषं मया दीपं ग्रहाणदेवेशा त्रैलोक्यद्विरापः दीपं दर्शयामि नैवेद्यार्थे ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् अमृती भव सत्यं वर्तेन परिषिञ्चामि महागणपतिर्वास्ते परिषिञ्चामि महागणपतये नैवेद्यार्थेदं कदलीफलं च महानैवेद्यं निवेदयामि तत्सदमृतमस्तु अमृतोपस्रमदे स्वाहा ओम प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ओम ब्रह्मणे स्वाहा कृपया परिरक्षिता मध्ये बुद्ध्यमृतमान् इयं समर्पयामि समर्पित कदलीफलं च महानैवेद्यं विसर्जयामि तृप्तिरस्तु नीराजने विनियोगः नीराजनार्थे पुष्पाक्षतां समर्पयामि सकलाराधनैश्वर्तितमस्तु ओम क्षेत्रस्याधिपतिं प्रार्थयेत् ओम क्षेत्रस्य पतिना भजगं हितेने विजयामसि धामश्वं पोषजित्वासरो वृणादीर्षे क्षेत्रपालाय नमः वास्तोऽष्पदे प्रतिजानीह्यस्मान् स्वामेषो नमीवो भवानः यत्ते महे प्रतिदन्नोजरस्वसन्न एधित्युपदे शुक्रे अमीवः वास्तोऽष्पदे विश्वारूपाण्या विशन् सखा सुषेव एदिनः गणपतिक्षेत्रपालवास्तोऽष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि ओम सुमुखश्चैकरन्दश्चाकपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नाढ्यो गणाधिपः धूम्रके दुर्गणाध्यक्षः फालचन्द्रो गजाननः द्वादशैतानि नामानि पठेषु व्यारपि विद्यारम्भे विवाहे प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रतन्तवदनौ ध्यायेत् सर्वविघ्नोपशान्तरे स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्यावासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे वृषदखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनषकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारिषष्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सरस्य उत्तरायणे ग्रीष्मऋतौ आषाढमासे शुक्लपक्षेऽद्य चतुर्दश्याजां तिथौ वासरस्तु मन्दवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्र युक्तायाम् एवं गुणविशेषण विशिष्टायां शुभतिथौ मम उपात्त दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थम् अनादि अविद्यावासनया प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादियोनिषु पुनः पुनः अनेकथा जनित्वा केनापि पुण्यकर्म विशेषण इदानीन्तनमनुष्ये द्विजन्मविशेषं प्राप्तवतोः धनिष्ठा नक्षत्रे कुम्भराशु जातस्य गणेशनामधेयस्य दीपू नाम्न्याः अश्विनी नक्षत्रे मेषराशौ जातायाः हर्षिता नाम्न्याः आश्लेषा नक्षत्रे कर्काटकराशौ जातायाः लिखित नामधेयस्य धरणी नक्षत्रे मेषराशौ जातायाः शिवराजनामधेयस्य श्रवणा नक्षत्रे मकरराशौ जातस्य रविकुमारनामधेयस्य चित्ता नक्षत्रे तुलाराशौ जातस्य कलावती नाम्न्याः आर्द्रा नक्षत्रे मिथुनराशौ जातायाः नागलक्ष्मी नाम्न्याः अनुराधा नक्षत्रे वृश्चिकराशौ जातायाः सुरेश कुमार नामधेयस्य शतभिषा नक्षत्रे कुंभराशौ जातस्य सेंथिल कुमार नामधेयस्य शुभ नक्षत्रे शुभराशौ जातायाः शुभ नक्षत्रे शुभराशौ रेवती नक्षत्रे मीनराशौ जातायाः गायत्री नाम्न्याः नागनंदिनी नाम्न्याः शुभ नक्षत्रे शुभराशौ जातायाः नागराणी नाम्न्याः अनुराधा नक्षत्रे वृश्चिकराशौ जातायाः रोहिदास नामधेयस्य शुभ नक्षत्रे शुभराशौ जातस्य प्रीति सुरेश नामधेयस्य शतभिषा नक्षत्रे कुंभराशौ जातस्य गिरीश नामधेयस्य धनुराशौ जातस्य पाण्डु नामधेयस्य सिंहराशौ मघानक्षत्रे जातस्य आरुष नामधेयस्य रोहिणी नक्षत्रे वृषभराशौ जातस्य दिव्या वीएल नामधेयस्य शतभिषा नक्षत्रे कुंभराशौ जातायाः शिल्पा नाम्न्याः आश्लेषा नक्षत्रे कर्काटकराशौ जातायाः सूर्यकांत गोपाल नामधेयस्य ज्येष्ठा नक्षत्रे वृश्चिकराशौ जातस्य
विजयलक्ष्मीनाम्न्याः रोहिणी नक्षत्रे वृषभराशौ जातायाः नारायणनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशौ जातस्य धीरजनामधेयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य सूरजनामधेयस्य उत्तराषाढानक्षत्रे मकरराशौ जातायाः भव्यानाम्न्याः पूर्वाषाढानक्षत्रे धनुराशौ जातायाः सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्यभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकामोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनवर्गयोश्च जन्माभ्यासात् जन्म प्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे यौवने वार्धकेषु जाग्रत् सुषुप्ति अवस्थासु मनोवाक्कायकर्मेन्द्रियव्यापारैः कामक्रोधलोभमोहमदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्यासुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां समरूपपातकानां निक्षिप्तायाः शरणागतायाः परप्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरौप्यपुरुस्तेज शूद्रप्रेष्यत्व अंत्यहीनसख्यसुतत्यागदारविक्रज मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्व निष्ठुरभाषण क्षेत्रहरणादि आतताजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्व विघातन परवञ्चन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षण निमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरण निमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां संकलीकरणानां मलिनीकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानाम् अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाणकर्मणः अतिशयफलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्रौषधविषचूर्णप्रयोग कृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवजनिततापत्रयनिवृत्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशतायुष्यसिद्ध्यर्थं पुत्रपौत्र धनधान्यतेजो लक्ष्म्यादि सकलसम्पत्समृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सवपक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थं श्रीबसवेश्वरक्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नेन परिसमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्ण अनुग्रह प्रसारसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्रमहायागमहाप्रायश्चित्तमङ्गल शिवाराधनं कर्म करिष्ये। ओम गणपति प्रार्थनं करिष्ये। ओम भद्रं गृह्णे विष्णुयावदेवाः भद्रं पश्येमाक्षभिर्जरत्राः हिरैरङ्गैस्तुष्टुवागुंस्तनूभिः यशेव देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शान्तिः शान्तिः शान्तिः। नमो प्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्फुरम्बोधनादीकरन्ताय विघ्ननाशिने शिवसुदाय श्रीवरदमूर्तये नमः। ओम शान्तिः शान्तिः शान्तिः। ओम नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्तिन्दराय ऋषीपते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तदाविने क्षेत्राणां पतये नमो नमः सूतायाहं चाजवनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पृथ्वीनां पतये नमो नमः स्तवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः कुकुमाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्ताजूनां पतये नमो नमो निचेरवे परिचराजारण्यानां पतये नमो नमः श्रीकाविभ्यो दिशाकं सद्भ्यो मुष्टदां पतये नमो नमो शिवद्भ्यो नक्तञ्जरद्भ्यः प्रगन्तानां पतये नमो नमः उष्णीषणे किरिचराजकुलुञ्चानां पतये नमो नमः इषुमद्भ्यो दण्डादिभ्यस्तवो नमो नमः आदेभ्यः प्रतिदधानेभ्यस्तवो नमो नमः
आयच्छद्भ्यो विसृजद्भ्यस्तवो नमो नमोऽस्यद्भ्यो विद्युद्भ्यस्तवो नमो नमः आसीनेभ्यश्चिदानेभ्यस्तवो नमो नमः स्वपद्भ्यो जाग्रद्भ्यस्तवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः समाभ्यस्तमापतिभ्यस्तवो नमो नमो अश्वेभ्योऽष्टपतिभ्यस्तवो नमः नमः व्याधिनीभ्यो विद्युन्दीभ्यस्तवो नमो नमः उगणाभ्यस्तमतेभ्यस्तवो नमो नमः क्षेभ्यो कृत्सपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्यः क्षुल्लकेभ्यस्तवो नमो नमो रथेभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनाभ्यस्तवो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यस्तवो नमो नमः ईशुकृभ्यो धन्मकृद्भ्यस्तवो नमो नमो मृगजुभ्यस्वनिभ्यस्तवो नमो नमः स्वभ्यस्वपतिभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्दिने च व्युत्पकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिबिविष्टाय च नमो मीढुष्टमाय च शुपदे च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिषीजसे च नमो वृद्धाय च संवर्धने च नमो अग्रियाय च प्रथमाय च नमः आशवे चातिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्जाय च वस्पन्द्याय च नमः स्रोतस्याय च द्वीत्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगर्भाय च नमो जघन्याय च बुद्धियाय च नमः स्तोभ्याय च प्रतिश्रियाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च साम्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आरुषेणाय च आसुरथाय च नमः शूराय च भुञ्जते च नमो ब्रह्मिणे च परोथिने च नमो ब्रह्मिणे च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो धृष्णवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे च श्रुतिपते च नमस्तीक्ष्णे च वेताय च नमः सायुधाय च सुधन्दने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमो राज्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वृषाय च वृषाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्भुजाय च हर्त्याय च नमो मात्याय च रेश्मिजाय च नमो वास्तव्याय च वास्तुवाय च नमस्तोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमोग्राय च भीमाय च नमो ग्रेवथाय च दूरेवथाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आचार्याय च लहाद्याय च नमः शुक्राय च भेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किंशिला दक्षिणाय च नमः कवर्धने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो औषधय्याय च निवेष्ठ्याय च नमः पाग्भव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लोलप्याय च नमः ऊर्जाय च ऊर्म्याय च नमः पर्ण्याय च पर्णसद्याय च नमो गुणवाणाय च अभिघ्रते च नमः आख्यदते च प्रख्यदते च नमो वह्किरिकेभ्यो देवानागमृतजेभ्यो नमो क्षीणकेभ्यो नमो विन्मुक्तेभ्यो नमः आनिर्हतेभ्यो नमः आमीवृत्केभ्यः ॐ शान्तिः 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 ॐ सहस्राणि सहस्रधा बाहुवोस्तव हेतजः तासामीशानो भगवः प्राचीनामुखाकृतिः सम्सदाशिवरुद्रानुमं भूद्भुवस्वरोम् आवाहयामि आवाहित सम्सदाशिवरुद्राय नमः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ॐ नमो भगवते रुद्राय हरिः ॐ नमस्ते रुद्रमन्यम उतो